श्रीपूर्णबोधगुरुतीर्थपजोब्धिपारा कामारिमाक्षविषमाक्षशिरस्पृशन्ति पूर्वोत्तरामिततरङ्गचरत्सु हंसा देवालिसेवितपराङ्घ्रिपयोजलग्ना जीवेशभेदगुणपूर्तिजगत्सु सत्त्वगीचोच्चभावमुखनक्रगणैः समेता दुर्वाजजापतिगिलैर्गुरुराघवेन्द्रवाग्देवता सरिदमो विमलीकरोतु श्रीराघवेन्द्रः सकलप्रदाता स्वपादकम् चध्वजभक्तिपद्भ्यः अघाद्रिसम्भेदनदृष्टिवज्रः क्षमासुरेन्द्रोऽभतु माम् सदाजम् श्रीराघवेन्द्रो हरिपादकञ्जनिषेवणाल्लभसमस्त सम्पत् देवस्वभावो दिविजद्रुमोजमिष्टप्रदोमे सततम् स भूयात् भव्यस्वरूपो भव दुःखतूलसङ्घाग्निचर्यः सुखधैर्यशाली समस्तदुष्टग्रहनिग्रहेशो दुरत्यजोपप्लवसिन्धुसेतुः निरस्तदोषो निरवद्यवेषः प्रत्यर्थिमूकत्वनिदानभाषः विद्वत्परिज्ञेयमहाविशेषो वाग्वैखरी निर्जितभव्यशेषः सन्तानसम्पत्परिशुद्धभक्तिविज्ञानवाग्देहसुपाटवादीन् ध शरीरोत्थसमस्तदोषान्हत्वा सनो व्याद्गुरुराघवेन्द्रः यत्पादोदकसञ्चयसुरनदी मुख्यापगासादिता सङ्ख्यानुत्तमपुण्यसङ्घविलसत्प्रख्यातपुण्यावहः दुस्तापत्रगदाशनो भुवि महावन्ध्यासु पुत्रप्रदो व्यङ्गस्वङ्गसमृद्धितो ग्रहमहापापहस्तत्पादकञ्जरजसा परिभूषिताङ्गा यत्पादपद्ममधुपायितमानसाये यत्पादपद्मपरिकीर्तनजीर्णवाचस्तद्दर्शनम् दुरितगाननदवभूतम् सर्वतन्त्रस्वतन्त्रोऽसौ श्रीमद्भवदवर्धनः विजयीन्द्रकराब्जोत्थसुधीन्द्रवरपुत्रकः श्रीराघवेन्द्रो यदिराड् गुरुर्मे ज्ञानभक्तिसुपुत्रायुर्यश श्रीपुण्यवर्धनः प्रतिवादिजजस्वान्तभेदचिह्नादरो गुरुः सर्वविद्याप्रवीणोऽन्यो राघवेन्द्रान्न विद्यते अपरोक्षीकृतश्रीषः समुपेक्षितभावजः अपेक्षितप्रदातान्यो राघवेन्द्रान्न विद्यते दजादाक्षिण्यवैराग्यवाक्पाटवमुखाङ्कितः शापानुग्रहशक्तोऽन्यो राघवेन्द्रान्न विद्यते अज्ञानविस्मृतिभ्रान्तिसंशजापस्मृतिक्षजाः तन्द्राकम्पवचष्टौङ्ख्यमुखा ये चेन्द्रियोद्भवाः दोषास्तेनाशमायान्ति राघवेन्द्रप्रसादतः ओम् श्रीराघवेन्द्राय नमः इत्यष्टाक्षरमन्त्रतः जपिताद्भावितान्नित्यभृष्टार्थास्युर्नसंशयः हन्तु नष्टायजान् दोषादात्मात्मीयसमुद्भवान् सर्वानपि पुमर्थांश्च ददातु गुरुरात्मभि ते इति कालत्र गे नित्यम् प्रार्थनाम् यः करोति सः इहामुत्राप्त सर्वेष्टो मोदते नात्र संशयः अगम्यमहिमालोके राघवेन्द्रो महायशाः श्रीमध्वमदुग्धाब्धिचन्द्रोगतु सदानघः सर्वजात्राफलावाद्यै यथाशक्तिप्रदक्षिणम् करोमि तव सिद्धस्य बृन्दावनगतम् जलम् शिरसाधारयाम्यद्य सर्वतीर्थफलात्तजे सर्वाभीष्टार्थसिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् वेदशास्त्रार्थज्ञानसिद्धजे संसारे क्षयसागरे प्रकृतितो गाधे सदा दुस्तरे सर्वावद्यजलग्रहैरनुपमैःष्कामादिभङ्गाकुले नानाविभ्रमदुर्भ्रमे वितभयस्तोमादिफेनोत्कटे दुःखोत्कृष्टविशेषमुद्धरगुरो मामग्नरूपम् सदा राघवेन्द्रगुरुस्तोत्रम् यः पठेद्भक्तिपूर्वकम् तस्य कुष्ठादिरोगाणाम् निवृत्तिस्त्वरजा भवेत् अन्धोऽपि दिव्यदृष्टिः स्यादेडमूकोऽपि वाक्पतिः पूर्णाजुः पूर्णसम्पत्तिस्तोत्रस्यास्य जपाद् भवेत् यस् पिबेज्जलमेतेन स्तोत्रेणैवाभिमन्त्रितम् तस्य कुक्षिगता दोषाः सर्वे नश्यन्ति तत्क्षणात् यद्बृन्दावनवासाद्यपङ्गुः खञ्जोऽपि वा जनः स्तोत्रेणादेन जः कुर्यात्प्रदक्षिण नमस्कृती स जङ्घालो भवेदेव गुरुराजप्रसादतः सोमसूर्योपरागे च पुष्यार्कादिसमागमे योऽनुत्तममिदम् स्तोत्रमष्टोत्तरशतम् जपेत् भूतप्रेतपिशाचादिपीडा तस्य न जायते एतत्स्तोत्रम् समुच्चार्य गुरोर्बृन्दावनान्तिके दीपसंयोजनाज्ञानम् पुत्रलाभो भवेद्ध्रुवम् परबादिजयोदिव्यज्ञानभक्त्यादिवर्धनम् सर्वाभीष्टप्रवृद्धिः स्यान्नात्रकार्याविचारणा राजजोरवहाव्याघ्रसर्पनक्रादिपीडनम् न जागतेऽस्य स्तोत्रस्य प्रभावान्नात्र संशयः यो भक्त्या गुरुराघवेन्द्रचरण द्वन्द्वम् स्मरन्यः पठेत् स्तोत्रम् दिव्यमिदम् सदा न हि भवेत्तस्य सुखम् किञ्चन किम् द्विष्टार्थसमृद्धिरेव कमलानाथप्रसादोदयात् कीर्तिर्दिग्विजिता विभूतिरतुलासाक्षी हजात्र हि इति श्रीराघवेन्द्रार्य गुरुरागप्रसादतः कृतम् स्तोत्रमिदम् पुण्यम् श्रीमद्भिर्षप्पडाभिधैः पूज्याय राघवेन्द्राय सत्यधर्मरताय च भजताङ्कल्पवृक्षाय नवताम् कामधेनवे आपादमौलिपर्यन्तम् गुरूणामाकृतिम् स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिध्यन्ति च मनोरथाः दुर्वादिध्वान्तरवदे वैष्णवेन्दी श्रीराघवेन्द्रगुरवे नमोऽत्यन्तदजालवे मू गत्प्रसादेन मुकुन्द राजराजाजते रिक्तो तमाश्रजे गुरुश्रीराघवेन्द्रार्यत्वावहं शरणम् गतः आयुरारोग्यवैश्वर्यम् दत्त्वाम् रक्ष रक्षवान् गुरुश्रीराघवेन्द्रार्यत्वावहं शरणम् गतः ज्ञानम् भक्तिम् च वैराग्यम् दत्त्वा त्वम् रक्ष रक्ष माम् इति श्रीमदप्पणाचार्यविरचित श्रीराघवेन्द्रस्तोत्रम् हरिः ओम्